वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरम् वन्दे पशूनां वन्दे सूर्यशशाङ्कवह्निनयनम् वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् अथ शिवमहिंनस्तोत्रम् पुष्पदन्त उवाच Jump. Yeah. दिविदा विषय कास्यो विशया किं वागपि सुरगुरोविस्मयफलम् ममत्वेतां वाणीं पुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथ व्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहे के जडिमीह यं स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वयि अनवसरदुस्तोह तधिय कुतर्कोऽयं कांश्चिन् मुखरयति अनीशो वा कुर्यात् भुवनजननेक परिहरो यतो मन्दास्मां प्रत्यमरवरसं स्मिन् पुरमथनतैर्वीस्मित इव स्तुवन् जीवेमि त्वा न खलु न भ्यां तव किमनुमृतिर्न भजति अयत्नालापाद्य त्रिभुवनमवैरमो व्यतिकरं दशास्यो यद्बाहो न बले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवेस्पुर्जितमिदम् अमूष्यत्वत्सेवा समधिगतसारम्भुजवनम् बलात्तैलासेऽपि त्वदधिवसतो विक्रमयत फल जाम चलिताम् गोष्ठशिरसि प्रतिष्ठातैयासे ध्रुवमुपचितो गुह्यति खल परिजनविधेयस्त्रिभुवन न तच्चित्रम् तस्मिन् परिवसितरि त्वचरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्मै पश्यन्निषत्पामितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि नु वामैव विभुतायद्यापीतारा कणगुणितफेनोकमरुचिप्रवाहो जगद्वीपाकारम् जलधिवलयम् रणपाणि विदक्षोऽस्ते तोयं त्रिपुरतृण भक्त्युद्रेक परिणतिमसं च द्रवपुरुषं क्षो दक्ष क्रतुपतिरदेशस्तनुभृता ऋषीणामाद्विजम् शरणदशदस्यास्युरगण दस क्रतुभेशस्त्व क्रतुफलविधान्यसनिनो ध्रुवम्

देहार्धघटना दवै नीत्वा मद्धा Tamo हलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्वौद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रयुण्यै शिवाय नमो शपरिणति चेतः क्लेशवश्यं क्व चेदम् क्वचतव तव गुणसी मोल्लङ्घिनी शश्वदुद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वसितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानामीश असुरसुरमुनिन्द्रैरर्चितस्येन्दुमौलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार हर हरनवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायोः पुत्रवान् कीर्तिमांश्च महेशान्ना परो देवो महिम्नो नापरा स्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थम् ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशी कुसुमदशननामा सर्वगन्धर्वराज शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीत् दिव्य दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयि पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रीयतां मे शिवः इति श्रीपुष्पदन्तविरचितं शिवमहिम्न स्तोत्रं सम्पूर्णम्